श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तरगतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये 30ोऽध्यायः। अथ कृष्णमनुस्मृत्य भीष्मे स्वां वसुताङ्गते कृत्वा कार्याणि सर्वाणि गङ्गामाश्वास्य दुःखिताम्। आश्वासितश्च कृष्णाभ्यां धर्मजो दुःखितः पुनः पराशरसुतेनोक्तः कृष्णेनानन्तराधसा। अपापे पापशङ्कित्वादश्वमेधैर्यजाच्युतम् कुरुष्व राज्यं धर्मेण पालया पालकाः प्रजाः। इत्युक्तः स तथा चक्रे त्यक्त्वा भोगांश्च कृत्स्नशः गोव्रतादिव्रतैर्युक्तः पालयामास मेदिनीम्। ददौ देयानि मुख्यानि यथा काममखण्डितम् नैवार्थी विमुखः कश्चिदभूद्योग्यः कथञ्चन। प्रष्टा च दाताखिलराजनम्यो यष्टा च धर्मात्मज एव तत्र बभूव पाण्डोर्गृहमावसंश्च राजाधिराजो वनिता निवृत्तः। भीमस्तु दौर्योधनमेव सद्मप्रपेदिवानूर्जितवीर्यलब्धम् कृष्णासहायः सुरराजयोग्यान् भुङ्क्तभोगान् युवराज एव। कृष्णा च पार्थाश्चतुरो विहाय सुव्यक्तसारस्वतशुद्धभावा रराजराजा वरजेन नित्यमनन्ययोगेन शिखेव वह्नेः। प्रीत्यैव विज्ञानयुजान्यपार्थैः संवादतः परिहृता गतभाविकाले अपि स्वकीयं पतिमेव भीममवाप्य सा पर्यचरन्मुदैव। रराजराजावरजस्तया सद्विरूपया सोमककाशिजातया श्रिया भुवा चैव यथाब्जनाभो निहत्य सर्वान् दितिजान् महाब्धौ। सर्वोत्तुङ्गो नामतः प्राणवायोरंशो निशायां गुरुपुत्रसूदितः। मातास्य देवीति च रौहिणेयी भीमप्रियासीद्या पुरास्यैव राका। अन्याश्चासुरवासुदेव्यो दिशो य आपश्च पूर्वं 20 ताभिर्युक्तो दैवतैरप्यलभ्या न भुङ्क्तभोगान् विबुधानुगार्चितः। ररक्षधर्मानखिलान् हरेः सनिधाय विप्राननुशास्य युक्तान् सद्वैष्णवान् विदुषः पञ्च ग्राममनुस्वकीयान्। दधारदण्डं तदवर्तिषु स्वयं जग्राह चान्वेव मुदाथ तद्गतान् तद्वृत्तमन्यैरपि विप्रवर्यैः संशोधयन् सर्वमसौ यथावत्। नावैष्णवः कश्चिदभूत् कुतश्चिन्नैवान्यनिष्ठो न च धर्महन्ता न विध्यवर्ती न च दुःखितो भून्नापूर्णवित्तश्च तदीयराष्ट्रे। वासिष्ठवृष्णिप्रवरौ प्रपश्यतान्तभ्यां च भीमेन मुनीश्वरैश्च संशिक्षितानां प्रथमाद्युगाच्च गुणाधिकः कलिरासीत् प्रजानाम्। शुभं महत्स्वल्पफलं कृते हि विपर्ययेणाशुभमेष दोषः तद्धीनमप्युच्च शुभं कृताद्युगाच्चक्रे कलिं मारुतिरच्युताश्रयात्। धनञ्जयः प्रोद्यतदण्ड आसीत् सदान्यचक्रेषु निजाग्रजेरितः विभीषयित्वा नृपतीन् सरत्नान् पदोर्नृपस्याग्रभुवोऽन्यपातयत्। तदैव कृष्णस्य मुखारविन्दाद्विनिसृतं तत्त्वविनिर्णयामृतम् पिबन् सुताद्याधिमसौ क्रमेण त्यजंश्च रेमे विरतातिभोगः। दुःशासनस्यावसथं सुभद्राचित्राङ्गदा सहितोऽध्यावसंश्च सचन्द्रिकाकान्तिरनूनबिम्बो नभस्थितश्चन्द्र इवात्यरोचत। समस्तभृत्याश्रितवेतनानां माद्रेय आसीत् प्रथमः प्रदाता। सदुर्मुखस्यावसथे वसच्च समद्रराजात्मजयाग्र्यवर्ती सन्धानभेदानुगतप्रवृत्तिस्तिष्ठंश्च दुर्मर्शनशुभ्रसद्मनी। नृपाङ्गरक्षः प्रगृहीतखड्गस्तस्यानुजो मागधकन्ययासीत्।
सेनापतिः कृप आसीद्युयुत्सुः स सञ्जयो विदुरश्चाम्बिकेयम् पार्थेरिताः पर्यचरन् स्वयं च सर्वे यथा दैवतमादरेण द्विरूपकृष्णप्रहितेषु पाण्डुषु क्षितिं प्रशासत्सु न कश्चनातुरः न चाक्रमान् मृत्युरभून्न नार्यो विभर्तृका नो विधुरानराश्च शब्दादयश्चासुरतीवहृद्यानि कामवर्षी च सुरेश्वरोऽभूत् प्रजा अनास्पृष्टसमस्ततापा अनन्यभक्त्याच्युतमर्चयन्ति पृथ्वी च गावः सरस्वती कानि कामदोहा अभवन् सदैव अब्दाब्धिनद्यो गिरिवृक्षजङ्गमाः सर्वेऽपि रत्नप्रभवा बभूवुः कृष्णाश्रयात् सर्वमिदं वशे ते विधाय सम्यक् परिपालयन्तः दिवीव देवा मुमुदुः सदैव मुनीन्द्रगन्धर्वनृपादिभिर्युताः समुज्ज्वला पाण्डवकीर्तिनारी पदं विधायासुरपक्षमूर्धसु वराभये चैव सताङ्कराभ्यां कृष्णप्रसूता जगदण्डमावृणोत् पातालपादां पृथिवीनितम्बामाकाशमध्यां करसन्तताशाम् ग्रहर्क्षताराभरणान्त्युवक्षसंविरिञ्चलोकस्थलसन्मुखाम्बुजाम् विकुण्ठनाथाभयहस्तमादरान्मूर्ध्ना वहन्तीं वरभारताख्याम् निशम्यतामीक्ष समस्तलोकाः पवित्रिता वेदि भवामि वान्याम् प्रपालयत्स्वेव धरां सकृष्णेष्वद्धैव पार्थेषु कलिर्बलिश्च सुपापदैत्यौ क्व च राष्ट्रविल्पवं सञ्चक्रतुस्तच्छ्रुतमाशु पार्थैः नृपेण कृष्णेन च साधु चोदितो भीमस्तदातौ सगणौ विजित्य बलिं प्रविद्राव्यकलिन्निबध्य समानयत् कृष्णनृपेन्द्रयोः पुरः पप्रच्छतं कृष्णपुरो युधिष्ठिर उदारधीः कले किमिति मे राष्ट्रं विप्लावयसि दुर्मते इत्युक्त आह कालोऽयं दुर्योधननिपातनम् आरभ्य मम तत्र त्वं बलादाक्रम्य तिष्ठसि ततो मया कृतो राष्ट्रविप्लवस्तेन राधिप तमाह राजा राज्ञां हि बलाद्राज्यं प्रवर्तते अपि कालभवं राष्ट्रं त्वदीयं मादृशैर्नृपैः ह्रियते बलवद्भिर्हि राज्याशाते कुतस्तदा कालो वा कारणं राज्ञो राजा वा कालकारणम् इति ते संशयो मा भूद्राजा कालस्य कारणम् तमुवाच कलिः काले मदीये त्वादृशः कुतः राजानं पूर्वमाविश्य विप्रांश्च स्यामहं नृप वासुदेवसहायेषु तेजो युष्मासु मे नहि क्व राजा सावृते युष्मान् यो मया नाभिभूयते मदीयकाले भूपालविप्रदेवविरोधिनी मद्दृष्टिपाते क्व गुणाः क्व वेदाः क्व सुयुक्तयः जगादनृपतिः सत्यं कलेवक्ष्यनृतोऽपि सन् मोचयेत्त्वार्तवचनाद्यदास्मत्सन्ततेः परम् विलुम्पस्यखिलान् धर्मान् करन् तत्रापि नोर्पय सीमाधिर्बहुवाक्यञ्च तुलामाने च मे करः तमाह भगवान् कृष्णो यावत् पाण्डवसन्ततिः तावन्न ते भवेच्छक्तिः प्रवृत्तस्यापि भूतले पाण्डवेभ्यः परं यावत् क्षेमकः क्रमवर्धिता क्षेमकात् परतः पूर्तिं शक्तिस्ते यास्यति ध्रुवम् न द्रष्टव्यं भूतलन्ते कुत एव स्पृशेर्भुवम् यावत् पार्था अहञ्चात्र ततो भुवि पदं कुरु इत्युक्तो वासुदेवेन मोचितो धर्मजेन च तान् प्रणम्य ययौ पारे समुद्रस्याश्रयद्गुहाम् पार्थाश्च कृष्णसहिता रक्षन्तः क्ष्मां मुदं ययुः एवं पार्थान् प्रतिष्ठाप्य शक्रप्रस्थे तु सार्जुनः क्रीडन् दिव्याः कथाः प्राह पुत्रशोकापनुत्तये गीतोक्तं विस्मृतं चास्मै पुनर्विस्तरतो वदत्
वाणी प्राणो वासुदेव इत्येतैरखिलं ततम् सर्वोत्तमत्वमेतेषां सर्वमेतद्वशे जगत् उत्तरोत्तरमेतेऽपि गुणोच्चास्तद्वशे परे इत्थं हरेर्वशे सर्वं गुणपूर्णश्च स प्रभुः एक एव न चान्योऽस्ति प्राणोच्चा तदधोरमा स हुताश इति प्रोक्तो हुतमत्यखिलं यतः वाक्प्राणमध्यगो नित्यं धारयत्यखिलं जगत् स ईशो ब्रह्मरुद्राद्या जीवा एव प्रकीर्तिताः एतस्यानादिसद्भक्ता मुक्तियोग्या हिते स्मृताः अनादिद्वेषिणो येऽस्मिंस्तमो योग्याः सुपापिनः मिश्रामध्या इति ज्ञेयाः संसारपरिवर्तिनः एवं जीवास्त्रिधा प्रोक्ता भवन्त्येते न चान्यथा तारतम्यं च विज्ञेयं लिङ्गैर्दैहिकमानसैः विष्णोर्लिङ्गानुसारित्वात् तारतम्यात् तदीक्षणम् विष्णोस्तदनुगानाञ्च प्रीतिकृद्धर्म ईरितः अधर्मोऽन्य इयन्निष्ठा प्रलापः किं करिष्यति एवमाद्यनुशास्याजः पार्थं पार्थैः सुसत्कृतः कथञ्चित्तानवस्थाप्य सुदूरानुगतान् प्रभुः सुभद्रासहितः प्रायाद्यानेन द्वारकापुरीम् समाधिविरतोदङ्कपरिपृष्टः पथि प्रभुः हतं दुर्योधनं प्राह सभ्रातृसुतसैनिकम् तं शिष्यवधकोपेन शप्तुमात्मानमुद्यतम् केशवोशमयद्वाक्यैर्विश्वरूपं प्रदर्श्य च मद्भक्तो नितरामेष मदाराधनतत्परः मामवज्ञाय निरयं मानुत्थानं व्रजेदिति कृपया वासुदेवेन बोधितः शान्तमानसः पश्चात्तापाभितप्तात्मा तमेव शरणं ययौ तस्मै देवो भयं दत्त्वा प्रेषयिष्ये मृतं तव दातुं शक्रमिति प्रोक्त्वा ययौ द्वारवतीं प्रभुः अथादिदेशदेवेशं वासुदेवो मृतं मुनेः देहीति वञ्चयिष्यामीत्याहसोऽपि क्षमापयन् ओमित्युक्तो भगवता तत्स्नेहात् स शचीपतिः सुजुगुप्सितमातङ्गवेषो भूत्वा मुनिं ययौ मूत्रस्रोतसि सौधं च निधाय कलशं वशी मूत्रयन्निवतं प्राह वासुदेवः सुधामिमाम् महर्षे प्रेषयामास तवार्थे तां पिबेति च समुत्रमिति मत्वा तं याहीत्येवाह भर्त्सयन् वञ्चयित्वैव तं शक्रो ययौ प्रीतस्वमालयम् असाधारणमन्नं हि देवानाममृतं सदा अन्यपीतिस्ततस्तस्य देवानां परमाप्रिया आत्मदत्तप्रसादाच्च स्वापराधात् प्रचालिते स्वपुरीं प्राप्य यदुभिः पूजितः शूरसूनवे वृत्तान्तं कथयामास केशवो यदुसंसदि वधमन्तरितं सूनोः सात्वतेशेन सात्वती प्रणम्य कथयेत्यूचे तत आह जनार्दनः ततः सुदुःखिताः शूरपुत्राद्या अभिमन्यवे श्राद्धदानानि बहुशश्चक्रुः केशवसंयुताः निवसत्यत्र विश्वेशे धर्मराजः क्रतोत्तमम् अश्वमेधमनुष्ठातुन्नाविन्दद्वित्तमञ्जसा हतशेषात् क्षत्रसङ्घात् करन्नैच्छद्दयापरः न च मध्यमकल्पेन यष्टुं तस्य मनोगतम् विज्ञाय नित्यविज्ञातनिखिलो बादरायणः आविर्भूतो हिमवतः शृङ्गं यत्राभिसङ्गतम् मेरुशृङ्गेण यत्रैव विष्णुः स्वात्मानमव्ययम् लोकस्य सङ्ग्रहाये जे कर्मबन्धोज्झितोऽपि सन् शङ्कराद्याः सुरा यत्र मरुत्तश्चेजिरे हरिम् दानवो वृषपर्वा च तत्रास्ति धनमक्षयम्
तच्छङ्करशरीरस्थं जामदग्न्यं हरिं परम् इष्ट्वैवानुज्ञया तस्य स्वीकृत्य यजते न च इत्याहव्यासवाक्यानुभीमोऽप्याह युधिष्ठिरम् धनस्य देवता विष्णुर्जामदग्न्योऽखिलेश्वरः स शङ्करशरीरस्थो यज्ञोच्छिष्टधनाधिपः तेनैव विष्णुना दत्तमर्जुनायास्त्रमुत्तमम् कार्याण्यन्यानि चास्माकं कृतान्येतेन विष्णुना स ब्रह्मरुद्रशक्रादिपददाताखिलेश्वरः स्वतन्त्रः परतन्त्रांस्तानावर्तयति चेच्छया प्रियोऽस्माकं प्रियास्तस्य सर्वदैव वयं नृप अतस्तदभ्यनुज्ञातधनेनैव यजामहे सोऽयं पितामहोऽस्माकं व्यासस्तन्नः प्रदास्यति इत्युक्त्वा तं पुरस्कृत्य कृष्णद्वैपायनं ययुः धनं कृष्णः समादाय समन्ताच्छतयोजनम् ददौ तेषां तेऽपि चोहुर्हस्त्युष्ट्राश्वनरादिभिः युधिष्ठिरमृते सर्वे भीमसेनपुरोगमाः यज्ञार्थमूहिरे भूरि स्वर्णमुद्यद्रविप्रभम् तदैव वासुदेवोऽपि स भार्यः स सुभद्रया आगच्छन् हस्तिनपुरं पथ्युदङ्केन पूजितः तत्कामवर्षिणो मेघांस्तस्य दत्वोदकार्थिनः सफलं स्ववरं कृत्वा जगाम गजसाह्वयम् आसन्नेष्वेव पार्थेषु व्यासे च पुरुषोत्तमे प्रविवेशपुरं कृष्णस्तदा सूतोत्तरामृतम् द्रौण्यस्त्रसूदितं बालं दृष्ट्वा कुन्त्यादिकाः स्त्रियः शरण्यं शरणं जग्मुर्वासुदेवं जगत्पतिम् प्रत्यक्षमात्मना गर्भे रक्षितं प्रसवे हतं पुनरुज्जीवयामास केशवः पार्थतन्तवे तदैव विविशुः पार्थाः सकृष्णाः सधनोच्चयाः सर्वे मुमुदिरे दृष्ट्वा पौत्रं केशवरक्षितम् ददौ दानानि बहुशो धर्मपुत्रो युधिष्ठिरः पौत्रजन्मनि हृष्टात्मा वासुदेवन्ननाम च कुन्ती कृष्णा सुभद्राभिर्वैराट्यान्याभिरेव च पाण्डवैः पुरुषैरन्यैः संस्तुतः प्रणतो हरिः ततः कृष्णाभ्यनुज्ञाताः पाराशर्यसदस्यकाः आरेभिरेष्वमेधन्ते मुनिभिर्ब्रह्मवादिभिः सर्वयज्ञात्मकं तेषामश्वमेधं जगत्पतिः कारयामास भगवान् कृष्णद्वैपायनः स्वयं साधनानि तु सर्वाणि शालाञ्चैव हिरण्मयीं पवमानसुतश्चक्रे कृष्णद्वैपायने रितः अथानुमन्त्रितोत्सृष्टं पुरोहितपुरस्कृतं तुरगं कृष्णसारङ्गमनुवव्राजवासविः स जित्वा रुन्धतः सर्वान् नृपतीञ्छस्त्रतेजसा चारयामास सर्वेषु राष्ट्रेष्वविजितोरिभिः युधिष्ठिराज्ञया तेन न कश्चिन्निहतस्तदा आहूताश्च नृपास्तेन यज्ञार्थं प्रीयताखिलाः मळलूरङ्क्रमात् प्राप्तस्तत्रैनं बभ्रुवाहनः अभ्ययादर्घ्यपाद्याद्यैस्तमाह विजयः सुतम् योद्धुकामोऽर्घ्यमादाय त्वयाद्याभिगतो ह्यहम् न प्रीये पौरुषं धिक्ते यन्मेध्याश्वो न वारितः तदापि पितृभक्त्यैनमयुध्यन्तमुलूपिका प्राहयुध्यस्व यत्प्रीत्यै गुरोः कार्यमसंशयम् प्रीणनायैव युध्यस्व पित्रे सन्दर्शयन् बलम् इत्युक्तो युधे पित्रा बलं सर्वं प्रदर्शयन् अर्जुनस्तु सुतस्नेहान् मन्दं योधयति स्मयन् स तु सर्वायुधक्षेपेऽप्यविकारन् धनञ्जयम् दृष्ट्वा बाल्यात् परीक्षायै मन्त्रपूतं महाशरम्
चिक्षेपपित्रे दैवेन तेनैनं मोह आविशत् मूर्छितं गुरुं दृष्ट्वा तद्भक्त्या भृशदुःखितः प्रायोपविष्टस्तन्माता विललापाति दुःखिता विजगर्ह तदोलूपीन्धिग्जगत्त्रयपूजितम् अजीघनो मे भर्तारं पुत्रेणैवाभिजानता लोकवीरं पतिं हत्वा न मे कार्यं सुतेन च पतिलोकमहं यास्ये तृप्ता भवकलिप्रिये इत्युक्त्वा मरणायैव तां विनिश्चितमानसां धरायां विलुठन्तीं च दृष्ट्वा भुजगनन्दिनी नागलोकात् समादाय विशल्यकरणीं क्षणात् स्थापयामास पतिं त्रिलोकातिरथन्तया प्रहस्योवाच च तदा श्रुतं वाक्यं पुरा मया सुरलोके सुरैः प्रोक्तं भीष्माद्यानातिधर्मतः यद्धतास्तेन दोषेण पार्थस्तेनातिवेदनाम् रणे व्रजेदिति न तत्परतः स्यादिति ह्यहम् वचनादेव देवानां युध्येत्यात्मजमब्रुवम् देवानामेव सङ्कल्पान्मूर्च्छितश्चार्जुनोऽभवत् भुक्तदोषफलश्चायं पुनर्भोक्ष्यति नान्यतः अन्येन पातितस्यास्य यशो नश्येत्त्रिलोकगम् नार्जुनस्य यशो नश्येदिति दैवैरिदं कृतम् इत्युक्तः प्रीतिमापेदे पुत्रभार्यायुतोऽर्जुनः द्वारकायाः समीपस्थं प्रद्युम्नाद्याः सुता हरेः प्रसह्याश्वमपाजह्रुराह्वयन्तोऽर्जुनं युधे सुभद्राहरणं मार्ष्टुन्नीते श्वेतैर्धनञ्जयः गौरवाद्वासुदेवस्य मातुलस्य च केवलम् मातुलायाब्रवीदश्वं हृतं पौत्रैरबन्धुवत् स निर्भत्स्य कुमारांस्तान्मेध्यमश्वममोचयत् मातुलं स प्रणम्याथ यज्ञार्थं तान् निमन्त्र्य च गच्छन् गजाह्वयन् दूतमग्रतो यापयन् नृपे सकृष्णः सहसोदर्यः श्रुत्वासौ प्राप्तमर्जुनम् प्रीतो बाष्पातिपूर्णाक्षो भ्रातृस्नेहादभाषत वासुदेव न पश्यामि दुर्लक्षणमथार्जुने केन दुर्लक्षणेनायं बहुदुःखी प्रवासगः पृष्टस्तं केशवः प्राह भ्राता ते दीर्घपिण्डिकः तेनायं दुःखबहुल इत्युक्त्वा पुनरेव च वदन्तमेव पाञ्चाली कटाक्षेण न्यवारयत् समस्तलक्षणाभिज्ञाः कृष्णः सत्यावृकोदरः कृष्णास पञ्चमो नास्ति विद्याशुद्धेयमञ्जसा प्रसङ्गात् प्राप्तुमिच्छेत्तां विद्याशीलो युधिष्ठिरः इति लोभात्तु पाञ्चाली वासुदेवन्यवारयत् तद्गौरवाद्वासुदेवो नोत्तरं प्रत्यभाषत विस्मारयामास च तं प्रब्रुवाणः कथान्तरम् उदरस्य किञ्चिदाधिक्यं वृषणाधिक्यमेव च सव्यबाहोस्तथाधिक्यं दुर्लक्षणमथार्जुने तन्नोक्तं वासुदेवेन दृश्यमानमपि स्फुटम् ज्ञानानन्दह्रासकराह्येते दोषाः सनातनाः समस्तजीवराशौ तु दुर्लक्षणविवर्जितौ पूर्णचित्सुखशक्त्यादेर्योग्यौ कृष्णा च मारुतिः अनादिदुःखहीनत्वे सुखाधिक्ये च लक्षणम् रुक्मिणी सत्यभामादिरूपायाश्रिय एव तु मुख्यं ततोऽपि मुख्यं तु स्वातन्त्र्यादेरशेषतः गुणराशेः परं लिङ्गं नित्यं व्यासादिरूपिणः विष्णोरेव न चान्यस्य सह्येकः पूर्णसद्गुणः साश्वेऽर्जुने यज्ञवाटं प्रविष्टेस्य सहोदराः पूजिताः पूजयामासुर्मुदिताः सह केशवाः ततः स यज्ञो यदुवीररक्षितो व्यासोपदिष्टो मुनिभिः प्रवर्तितः
अशोभतालं सकलैर्नृपैश्च समागतैर्विप्रवरैश्च जुष्टः सकृष्णयुग्मेन च भार्गवेण त्रिधा विभक्तेन परेण पुंसा अधिष्ठितो शोभत विश्वमेतद्विश्वादिरूपेण यथैव तेन यथा विरिञ्चस्य पुरा स यज्ञो यथैव शक्रस्य शतक्रतुत्वे तथैव सोऽभूद्विधिशर्वशक्रपूर्वैः सुरैराविरलङ्कृतोऽधिकम् न देवगन्धर्वमुनिस्वधर्ममर्त्यादिकेष्वाससयोऽत्र नास स्वलङ्कृतैर्नाकिजनैः सकान्तैररूरुचन्नाकवदेतदोकः तत्रैव तत्त्वानि ससंशयानि निःसंशयान्यासुरलं विवादे परस्परोत्थे हरिणा त्रिरूपिणा संस्थापितान्यग्रवचोभिरुच्चैः प्रगीतगन्धर्ववरः प्रणृत्तसदप्सराः सन्ततवादिविप्रः विवेचयद्देव नृपौघ एकोरराजराजाखिलसत्क्रतूनाम् समस्तदेव्यः सह वासुदेव्यः स्वलङ्कृताः फुल्लमुखारविन्दाः विचेरुरत्रैव सहाप्सरोभिर्निषेदुरप्यच्युतसत्कथारमाः न वै मुमुक्षुर्न बुभूषुरत्र न वै विवित्सुश्च कुतो बुभुक्षुः नासत्यकामा अभवन् कुतश्चित् प्रदातरि प्राज्ञवरे नीलात्मजे दिने दिने तत्र महान्न पर्वताः सभक्षसारारसवन्त ऊर्जिताः नद्यः पयः सर्पिरजस्रपूर्णाः समाक्षिकाद्या अपि पायसह्रदाः ह्रदा महान्तस्त्रिदशादियोग्याः सुयोगयुक्ता हरिचन्दनादेः तथाञ्जनालक्तकमुख्यमण्डनद्रव्याग्र्यवाप्यो मणिकाञ्चनोद्भवाः यथेष्टपानाशनभोगशिष्टाः सहस्रशो मारुतिना तु कारिताः गन्धारसाद्याश्च समस्तभोगादिवीव तत्रासुरतीव हृद्याः नैतादृशः कश्चन भूतपूर्वो मखो विना रामविरिञ्चवज्रिणाम् मखानिति प्रोचुरशेषलोका दृष्ट्वा मखन्तं पुरुषोत्तमेरितम् स एव मद्धा हरिदैवतः क्रतुः पञ्चाश्वमेधात्मक उच्चकल्पः दिने दिने स्फृद्धगुणो बभूव मुदा वहो वत्सरपञ्चकत्रयम् यज्ञावसाने निखिलाश्च पाण्डवाः कृष्णा च पृथ्वीमखिलां सवित्ताम् माङ्गल्यमात्रं दयिता शरीरे निधाय सर्वाभरणानि चैव समर्पयामासुरजे वरेण्ये व्यासे विभागाय यथोक्तमृत्विजाम् प्रियो विभागो यदमुष्य विष्णोरतो विभागार्थमिवार्पयंस्ते हृदा समस्तं हरयेऽर्पितं तैः स हि द्विजस्थोऽपि समस्तकर्ता देहेन्द्रियप्राणमनांसि चेतनैः सहैव तस्मा अतिसृज्य नेमुः त्वदीयमेतन्निखिलं वयं च नास्त्यस्मदीयं क्व च किञ्चनेश स्वतन्त्र एकोऽसि न कश्चिदन्यः सर्वत्र पूर्णोऽसि सदेति हृष्टाः ततो विभक्ते मुनयो वदंस्ते प्रत्यर्पयामो वयमेषु राज्यम् पूर्णा हिरण्येन वयं धरायाः प्रपालने योग्यतमा इमे हि पार्थाः स भार्या द्विजवाक्यमेतन्निशम्य कृष्णाय पुनः प्रणम्य ऊचुस्तपोनोऽस्तु वनेऽर्पयित्वा राज्यं मखान्ते त्वयि धर्मलब्धम् इतीरितः प्राह स बादरायणो मुनीश्वरैरप्यभियाचितः प्रभुः हिरण्यमेव स्वमिदं मुनीनां मदाज्ञया भुन्ध्वमशेषराज्यम् समर्पितं मे फलवच्च तत्स्यात् पुनर्ग्रहो नैव च दोषकारी पितामहोऽहं भवतां विशेषतो गुरुः पतिश्चैव ततो मदर्हथ इतीरितास्ते प्रतिपद्य राज्यं ददुर्हिरण्यं निखिलं च तस्मै विभज्य विप्रान् स निजन्तु भागमदात् पृथायै निखिलं प्रसन्नः स भार्यकाणां वररत्नभूषणान्यशेषतः पुत्रभुवां प्रदाय पृथक् पृथग् योग्यवरानथैभ्यः प्रादात् प्रभुस्ते मुदिताः प्रणेमुः तद्यज्ञपञ्चकमजस्त्रिगुणां स येभ्यः सद्दक्षिणां क्रतुपतिर्निखिलामवाप्य
चक्रेष्वमेधत्रयमेकमेवन्तेषां हरिर्बहुसुरवणकनामधेयम् सकृष्णेष्वथ पार्थेषु सुस्नातावभृथेष्वलम् पञ्चेन्द्रवद्विराजत्सु स्तूयमानेष्वशीश्वरैः स्तूयमाने च तद्यज्ञे क्रोधो न कुलताङ्गतः कृत्वोग्रगर्जनं यज्ञन्तांश्च यज्ञकृतोऽखिलान् गर्हयन्नूचिवानित्थं भार्यापुत्रस्नुषान्वितः सक्तुप्रस्थमदाद्विप्रौञ्छवृत्तिः सुभक्तितः धर्मायातिथये तस्य कलान्नार्हति षोडशीम् यज्ञोऽयमिति हेतुञ्च विप्रैः पृष्टोऽभ्यभाषत अतिथेस्तस्य पादोदक्लिन्नः पार्श्वो हिरण्मयः एको ममाभूदपरः सर्वतीर्थादिकेष्वपि मज्जतो वभृथेष्वद्धा यज्ञानामत्र चादरात् नाभूदित्यथ तत्तत्त्ववेदिभिर्मुनिपुङ्गवैः कृष्णेन च तमोन्धन्तं प्रापयद्भिस्मिते कृते अदर्शनं जगामाशु तमः प्राप च कालतः तदर्थमेव हैरण्यः पार्श्वस्तस्याभवत्पुरा कृष्णस्य पाण्डवानां च मखादेश्च गुणान् बहून् वदन्तो भर्त्सयाञ्चक्रुस्तन्मतज्ञा मधुद्विषः श्राद्धार्थं हि पयः पूर्वं जमदग्नेरदूषयत् नाकुलेनैव रूपेण क्रोधस्तं पितरोशपन् भवत्वन्न कुलस्तावद्यावद्धर्मादिकान् सुरान् क्षेप्स्यसीति तमो घोरं भूयः पापेन यात्वयम् इत्यभिप्रेत्य तैः शप्तस्तथा कृत्वा तमोऽभ्ययात् यद्यप्यल्पधनत्यक्तं वित्तं बहुफलं भवेत् तथाप्यनन्तफलदाः कर्तुरेव महागुणाः सतां प्रीतिश्च तत्रापि सद्वरो हरिरेव हि पार्थेभ्योऽभ्यधिकः कर्ता समो वा को गुणैर्भवेत् सतान् च प्रवरो विष्णुः सद्भिर्मुनिसुरैर्युतः प्रत्यक्षतः कारयति पार्थैः प्रियतमैश्च तैः यं मखप्रवरन्तस्य समं किं शुभसाधनम् पठन्ति पैङ्गिनश्चैतान् मन्त्रानन्वर्थकानिह अवैष्णवकृतं कर्म सर्वमन्तवदुच्यते अनन्तं वैष्णवकृतं तत्र वर्णक्रमात् परम् वैष्णवैरपि मर्त्यैर्यत्कृतं शतगुणं ततः गान्धर्वं कर्म तस्माच्च पितृभिर्मुनिभिस्ततः देवशक्रशिवब्रह्मकृतं तस्मात् क्रमेण च शतोत्तरमिति ज्ञेयन्नान्यद्ब्रह्मकृतोपमम् वैष्णवत्वं क्रमाद्वृद्धं ब्रह्मान्तं जीवराशिषु फलाधिक्यं कर्मणां हि विष्णोः प्रीत्यैव नान्यथा विनिन्द्यतान् सुसत्त्वस्थां स्तमोन्धमुपजग्मिवान् अथ पृष्टो वासुदेवः सुरविप्रादिसंसदि युधिष्ठिरेण संहृष्टो जगादाशेषतः प्रभुः ते च श्रुत्वाखिलान् धर्मान् भक्त्या परमया युताः पूजयन्तो जगन्नाथमापुश्च परमां मुदम् इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये 30 श्रीमद्वेषार्पणमस्तु।